श्री शनि स्तोत्र कोणोन्तकोराद्रमयोऽथ बभ्रुः कृष्णः शनिः पिङ्गलमन्दसौरिः नित्यं स्मृतो यो हरते च पीडां तस्मै नमः श्री रविनन्दनाय सुरासुराः किं पुरुषोरगेन्द्र गन्धर्वविद्याधरपन्नगाश्च पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्री रविनन्दनाय नरा नरेन्द्रा पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गाः पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्री रविनन्दनाय देशाश्च दुर्गाणि वनानि यत्र सेनान्निवेशाः पुरपत्तनानि पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्री रविनन्दनाय तिलैर्यवैर्माश गुणान्नदानैर् लोहेन नीलाम्बरदानतो वा प्रीणातिमन्त्रैर्निजवासरे च तस्मै नमः श्री रविनन्दनाय प्रयागकूले यमुनातटे च सरस्वतीपुण्यजले गुहायां यो योगिनां ध्यानगतोऽपि सूक्ष्मस् तस्मै नमः श्री रविनन्दनाय अन्यप्रदेशात् स्वगृहं प्रविष्टस्तदीयवारे स नरः सुखी स्यात् गृहाद् गतो यो न पुनः प्रयाति तस्मै नमः श्री रविनन्दनाय सृष्टा स्वयंभूर्भुवनत्रयस्य प्राता हरीशो हरते पिनाकी एकास्त्रिधारी जजुः साममूर्तिस् तस्मै नमः श्री रविनन्दनाय शन्यष्टकं यः प्रयतः प्रभाते नित्यं सुपुत्रैः पशुबान्धवैश्च पठेत् तु सौख्यं भुवि भोगयुक्तः प्राप्नोति निर्वाणपदं तदन्ते कोणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः एतानि दशनामानि प्रातरुत्थाय यः पठेत् शनैश्चरकृता पीडा न कदाचिद् भविष्यति श्रीब्रह्माण्डपुराणे श्रीशनैश्चरस्तोत्रं श्रीशनिदेवार्पणमस्तु ॐ शं शनैश्चराय नमः कोणोन्तकोराद्रमयोऽथ बभ्रुः कृष्णः शनिः पिङ्गलमन्दसौरिः नित्यं स्मृतो यो हरते च पीडां तस्मै नमः श्री रविनन्दनाय सुरासुराः किं पुरुषोरगेन्द्र गन्धर्वविद्याधरपन्नगाश्च पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्री रविनन्दनाय नरा नरेन्द्राः पशवो मृगेन्द्राः वन्याश्च ये कीटपतङ्गभृङ्गाः पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्री रविनन्दनाय देशाश्च दुर्गाणि वनानि यत्र सेनान्निवेशाः पुरपत्तनानि पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्री
रविनंदनाय तिलैर्यवैर्माश गुणान्नदानैर् लोहेन नीलांबरदानतो वा प्रीणातिमन्त्रैर्निजवासरे च तस्मै नमः श्री रविनंदनाय प्रयागकूले यमुना तटे च सरस्वती पुण्यजले गुहायां यो योगिनां ध्यानगतोपि सूक्ष्मस्तस्मै नमः श्री रविनंदनाय अन्य प्रदेशात् स्वगृहं प्रविष्टस्तदीयवारे सनरह सुखी स्यात् गृहात् गतो यो न पुनः प्रयाति तस्मै नमः श्री रविनंदनाय सृष्टा स्वयंभूर्भुवनत्रयस्य प्राता हरीशो हरते पिनाकी एकास्त्रिधारी यजुहुसाम मूर्तिस् तस्मै नमः श्री रविनंदनाय शन्यष्टकं यः प्रयतः प्रभाते नित्यं सुपुत्रैः पशुबान्धवैश्च पठेत्तु सौख्यं भुवि भोगयुक्तः प्राप्नोति निर्वाण पदं तदन्ते कोणस्थः पिंगलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः एतानि दशनामानि प्रातरुत्थाय यः पठेत् शनैश्चरकृता पीडा न कदाचिद् भविष्यति श्रीब्रह्माण्डपुराणे श्रीशनैश्चरस्तोत्रं श्रीशनिदेवार्पणमस्तु ॐ शं शनैश्चराय नमः कोणोऽन्तकोरौद्रमयोऽथ बभ्रुः कृष्णः शनिः पिङ्गलमन्दसौरिः नित्यं स्मृतो यो हरते च पीडां तस्मै नमः श्री रविनन्दनाय सुरासुराः किं पुरुषोरगेन्द्र गन्धर्वविद्याधरपन्नगाश्च पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्री रविनन्दनाय नरा नरेन्द्रा पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गाः पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्री रविनन्दनाय देशाश्च दुर्गाणि वनानि यत्र सेनानिवेशाः पुरपत्तनानि पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्री रविनन्दनाय तिलैर्यवैर्माश गुणान्नदानैर् लोहेन नीलांबरदानतो वा प्रीणातिमन्त्रैर्निजवासरे च तस्मै नमः श्री रविनन्दनाय प्रयागकूले यमुना तटे च सरस्वती पुण्यजले गुहायां यो योगिनां ध्यानगतोपि सूक्ष्मस्तस्मै नमः श्री रविनन्दनाय अन्य प्रदेशात् स्वगृहं प्रविष्टस्तदीयवारे सनरह सुखी स्यात् गृहात् गतो यो न पुनः प्रयाति तस्मै नमः श्री रविनन्दनाय सृष्टा स्वयंभूर्भुवनत्रयस्य प्राता हरीशो हरते पिनाकी एकास्त्रिधारी यजुहुसाम मूर्तिस् तस्मै नमः श्री रविनन्दनाय
शन्यष्टकम् यः प्रयतः प्रभाते नित्यं सुपुत्रैः पशुबान्धवैश्च पठेत् सौख्यं भुवि भोगयुक्तः प्राप्नोति निर्वाण पदं तदन्ते कोणस्थः पिंगलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः एतानि दशनामानि प्रातरुत्थाय यः पठेत् शनैश्चरकृता पीडा न कदाचिद् भविष्यति। श्रीब्रह्माण्डपुराणे श्रीशनैश्चरस्तोत्रं श्रीशनिदेवार्पणमस्तु। ॐ शं शनैश्चराय नमः। कोणोऽन्तको रौद्रमयोऽथ बभ्रुः कृष्णः शनिः पिङ्गलमन्दसौरिः नित्यं स्मृतो यो हरते च पीडां तस्मै नमः श्री रविनन्दनाय। सुरासुराः किं पुरुषोरगेन्द्र गन्धर्वविद्याधरपन्नगाश्च पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्री रविनन्दनाय। नरा नरेन्द्राः पशवो मृगेन्द्राः वन्याश्च ये कीटपतङ्गभृङ्गाः पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्री रविनन्दनाय। देशाश्च दुर्गाणि वनानि यत्र सेनानिवेशाः पुरपत्तनानि पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्री रविनन्दनाय। तिलैर्यवैर्माशगुणान्नदानैर् लोहेन नीलाम्बरदानतो वा प्रीणातिमन्त्रैर्निजवासरे च तस्मै नमः श्री रविनन्दनाय। प्रयागकूले यमुनातटे च सरस्वतीपुण्यजले गुहायां यो योगिनां ध्यानगतोऽपि सूक्ष्मस्तस्मै नमः श्री रविनन्दनाय। अन्यप्रदेशात् स्वगृहं प्रविष्टस्तदीयवारे स नरः सुखी स्यात् गृहाद् गतो यो न पुनः प्रयाति तस्मै नमः श्री रविनन्दनाय। सृष्टा स्वयंभूर्भुवनत्रयस्य प्राता हरीशो हरते पिनाकी एकास्त्रिधारी यजुहुसाममूर्तिस्तस्मै नमः श्री रविनन्दनाय। शन्यष्टकं यः प्रयतः प्रभाते नित्यं सुपुत्रैः पशुबान्धवैश्च पठेत् सौख्यं भुवि भोगयुक्तः प्राप्नोति निर्वाण पदं तदन्ते कोणस्थः पिंगलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः एतानि दशनामानि प्रातरुत्थाय यः पठेत् शनैश्चरकृता पीडा न कदाचिद् भविष्यति। श्रीब्रह्माण्डपुराणे श्रीशनैश्चरस्तोत्रं श्रीशनिदेवार्पणमस्तु। ॐ शं शनैश्चराय नमः। कोणोऽन्तको रौद्रमयोऽथ बभ्रुः कृष्णः शनिः पिङ्गलमन्दसौरिः नित्यं स्मृतो यो हरते च पीडां तस्मै नमः श्री रविनन्दनाय। सुरासुराः किं पुरुषोरगेन्द्र गन्धर्वविद्या
विद्याधरपन्नगाश्च पीड्यन्ति सर्वे विषमास्थितेन तस्मै नमः श्री रविनन्दनाय नरा नरेन्द्रा पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गा पीड्यन्ति सर्वे विषमास्थितेन तस्मै नमः श्री रविनन्दनाय देशाश्च दुर्गाणि वनानि यत्र सेनानिवेशाः पुरपत्तनानि पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्री रविनन्दनाय तिलैर्यवैर्माश गुणान्नदानैर् लोहेन नीलाम्बरदानतो वा प्रीणातिमन्त्रैर्निजवासरे च तस्मै नमः श्री रविनन्दनाय प्रयागकूले यमुनातटे च सरस्वतीपुण्यजले गुहायां यो योगिनां ध्यानगतोऽपि सूक्ष्मस्तस्मै नमः श्री रविनन्दनाय अन्यप्रदेशात् स्वगृहं प्रविष्टस्तदीयवारे स नरः सुखी स्यात् गृहाद् गतो यो न पुनः प्रयाति तस्मै नमः श्री रविनन्दनाय सृष्टा स्वयंभूर्भुवनत्रयस्य प्राता हरीशो हरते पिनाकी एकास्त्रिधारी यजुहुसाममूर्तिस्तस्मै नमः श्री रविनन्दनाय शन्यष्टकं यः प्रयतः प्रभाते नित्यं सुपुत्रैः पशुबान्धवैश्च पठेत्तु सौख्यं भुवि भोगयुक्तः प्राप्नोति निर्वाणपदं तदन्ते कोणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः एतानि दशनामानि प्रातरुत्थाय यः पठेत् शनैश्चरकृता पीडा न कदाचिद् भविष्यति श्रीब्रह्माण्डपुराणे श्रीशनैश्चरस्तोत्रं श्रीशनिदेवार्पणमस्तु ॐ शं शनैश्चराय नमः कोणोऽन्तकोरौद्रमयोऽथ बभ्रुः कृष्णः शनिः पिङ्गलमन्दसौरिः नित्यं स्मृतो यो हरते च पीडां तस्मै नमः श्री रविनन्दनाय सुरासुराः किं पुरुषोरगेन्द्रा गन्धर्वविद्याधरपन्नगाश्च पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्री रविनन्दनाय नरा नरेन्द्रा पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गाः पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्री रविनन्दनाय देशाश्च दुर्गाणि वनानि यत्र सेनानिवेशाः पुरपत्तनानि पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्री रविनन्दनाय तिलैर्यवैर्माश गुणान्नदानैर् लोहेन नीलाम्बरदानतो वा प्रीणातिमन्त्रैर्निजवासरे च तस्मै नमः श्री रविनन्दनाय प्रयागकूले यमुनातटे च सरस्वतीपुण्यजले गुहायां
यो योगिनां ध्यानगतोपि सूक्ष्मस्त तस्मै नमः श्री रविनन्दनाय। अन्य प्रदेशात् स्वगृहं प्रविष्टस्त तदीयवारे स नरः सुखी स्यात् गृहात् गतो यो न पुनः प्रयाति। तस्मै नमः श्री रविनन्दनाय। सृष्टा स्वयंभूर्भुवनत्रयस्य प्राता हरीशो हरते पिनाकी एकास्त्रिधारी यजुहुसाममूर्तिस् तस्मै नमः श्री रविनन्दनाय। शन्यष्टकं यः प्रयतः प्रभाते नित्यं सुपुत्रैः पशुबान्धवैश्च पठेत् सौख्यं भुवि भोगयुक्तः प्राप्नोति निर्वाण पदं तदन्ते। कोणस्थः पिंगलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः। एतानि दशनामानि प्रातरुत्थाय यः पठेत् शनैश्चर कृता पीडा न कदाचिद् भविष्यति। श्री ब्रह्मांड पुराणे श्री शनैश्चर स्तोत्रम् श्री शनिदेवार्पणमस्तु। ओम शं शनैश्चराय नमः। कोणोऽन्तको रौद्रमयोऽथ बभ्रुः कृष्णः शनिः पिङ्गलमन्दसौरिः नित्यं स्मृतो यो हरते च पीडां तस्मै नमः श्री रविनन्दनाय। सुरासुराः किं पुरुषोरगेन्द्र गन्धर्वविद्याधरपन्नगाश्च पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्री रविनन्दनाय। नरा नरेन्द्राः पशवो मृगेन्द्राः वन्याश्च ये कीटपतङ्गभृङ्गाः पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्री रविनन्दनाय। देशाश्च दुर्गाणि वनानि यत्र सेनानिवेशाः पुरपत्तनानि पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्री रविनन्दनाय। तिलैर्यवैर्माशगुणान्नदानैर्लोहेन नीलाम्बरदानतो वा प्रीणात्तिमन्त्रैर्निजवासरे च तस्मै नमः श्री रविनन्दनाय। प्रयागकूले यमुनातटे च सरस्वतीपुण्यजले गुहायां यो योगिनां ध्यानगतोऽपि सूक्ष्मस्त तस्मै नमः श्री रविनन्दनाय। अन्य प्रदेशात् स्वगृहं प्रविष्टस्त तदीयवारे स नरः सुखी स्यात् गृहात् गतो यो न पुनः प्रयाति। तस्मै नमः श्री रविनन्दनाय। सृष्टा स्वयंभूर्भुवनत्रयस्य प्राता हरीशो हरते पिनाकी एकास्त्रिधारी यजुहुसाममूर्तिस् तस्मै नमः श्री रविनन्दनाय। शन्यष्टकं यः प्रयतः प्रभाते नित्यं सुपुत्रैः पशुबान्धवैश्च पठेत् सौख्यं भुवि भोगयुक्तः प्राप्नोति निर्वाण पदं तदन्ते। कोणस्थः पिंगलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः। एतानि दशनामानि
प्रातरुत्थाय यः पठेत् शनैश्चर्कृता पीडा न कदाचिद् भविष्यति। श्री ब्रह्मांड पुराणे श्री शनैश्चर स्तोत्रम् श्री शनिदेवार्पणमस्तु। ओम शं शनैश्चराय नमः। कोणोऽन्तकोरौद्रमयोऽथ बभ्रुः कृष्णः शनिः पिङ्गलमन्दसौरिः नित्यं स्मृतो यो हरते च पीडां तस्मै नमः श्री रविनन्दनाय। सुरासुराः किं पुरुषोरगेन्द्र गन्धर्वविद्याधरपन्नगाश्च पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्री रविनन्दनाय। नरा नरेन्द्राः पशवो मृगेन्द्राः वन्याश्च ये कीटपतङ्गभृङ्गाः पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्री रविनन्दनाय। देशाश्च दुर्गाणि वनानि यत्र सेनानिवेशाः पुरपत्तनानि पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्री रविनन्दनाय। तिलैर्यवैर्माश गुणान् दानैर् लोहेन नीलाम्बरदान तो वा प्रीणाति मन्त्रैर्निजवासरे च तस्मै नमः श्री रविनन्दनाय। प्रयागकूले यमुना तटे च सरस्वती पुण्यजले गुहायां यो योगिनां ध्यानगतोऽपि सूक्ष्मस्तस्मै नमः श्री रविनन्दनाय। अन्यप्रदेशात् स्वगृहं प्रविष्टस्तदीयवारे स नरः सुखी स्यात् गृहाद् गतो यो न पुनः प्रयाति तस्मै नमः श्री रविनन्दनाय। सृष्टा स्वयंभूर्भुवनत्रयस्य प्राता हरीशो हरते पिनाकी एकास्त्रिधारी यजुहुसाममूर्तिस्तस्मै नमः श्री रविनन्दनाय। शन्यष्टकं यः प्रयतः प्रभाते नित्यं सुपुत्रैः पशुबान्धवैश्च पठेत् सौख्यं भुवि भोगयुक्तः प्राप्नोति निर्वाणपदं तदन्ते। कोणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः। एतानि दशनामानि प्रातरुत्थाय यः पठेत् शनैश्चर्कृता पीडा न कदाचिद् भविष्यति। श्री ब्रह्मांड पुराणे श्री शनैश्चर स्तोत्रम् श्री शनिदेवार्पणमस्तु। ओम शं शनैश्चराय नमः।